श्रीराम भुजंग प्रयात स्तोत्रम् विशुद्धं परं सच्चिदानंद रूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महेशं प्रपद्ये। यदा वर्णयत् कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यां तदेकं परं तारक ब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। वनद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्चरीमञ्जरी लोलमालम्। लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिररत्नस्फुरत्कादिनीराजनाराधिताङ्घ्रिम्। पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्यं न मन्ये न मन्ये न मन्ये। यदा मत्समीपं कृतान्तः समेत्य प्रचण्ड प्रकोपैर्भटैर्भीषयेन्मं तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम्। निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकेयीनन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमाना। स्वभक्ताग्रगण्यैः कपीशैर्महीषैः अनेकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्त्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो माम्। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत् त्वदन्यं न मन्ये। यतो भूतमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं। नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं। नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं। नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय। नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे।
नमस्ते नमस्ते समस्त प्रपंच प्रभोग प्रयोग प्रमाण प्रवीण मदीयम् मनस्त्वत्पदद्वन्द्वसेवम् विधातुम् प्रवृत्तम् सुचैतन्य सिद्धे शिलापि त्वदङ्घ्रि क्षमा सङ्गिरेणु प्रसादाधिचैतन्यमाधत्त राम नरस्त्वत्पदद्वन्द्व सेवा विधान सुचैतन्यमेतीति किञ्चित्रमत्र पवित्रम् चरित्रम् विचित्रम् त्वदीयम् नराये स्मरन्त्यन्वहम् रामचन्द्र भवन्तम् भवान्तम् भरन्तम् भजन्तो लभन्ते कृतान्तम् न पश्यन्त्यतोऽन्ते स्वपुण्यः सगण्यः शरण्यो ममायम् नरो वेदयो देवचूडामणिम् त्वाम् सदाकारमेकम् चिदानन्दरूपम् मनोवागगम्यम् परम् धाम राम प्रचण्ड प्रताप प्रभावाभिभूत प्रभूतारिवीर प्रभो रामचन्द्र बलन्ते कथम् वर्ण्यतेतीव बाल्ये यतो खण्डिचण्डीशकोदण्डदण्डम् दशग्रीवमुग्रम् सपुत्रम् समित्रम् सविदुर्गमध्यस्थरक्षो गणेशम् भवन्तम् विना रामवीरो नरो वासुरो वामरो वा जयेत्तत्त्रिलोक्याम् सदा राम रामेति रामामृतम् ते सदा राममानन्दनिष्यन्दकन्दम् पिबन्तम् नमन्तम् सुदन्तम् हसन्तम् हनूमन्तमन्तर्भजेतम् नितान्तम् सदा राम रामेति रामामृतम् ते सदा राममानन्दनिष्यन्दकन्दम् पिबन्नन्वहम् नन्वहम् नैव मृत्योः बिभेमि प्रसादादसादात्तवैव असीता समेतैरकोदण्डभूषैः असौमित्रिवन्द्यैरचण्डप्रतापैः अलङ्केशकालैरसुग्रीवमित्रैः अरामाभिधेयैरलम् दैवतैर्नः अवीरासनस्थैरचिन्मुद्रिकाढ्यैः अभक्ताञ्जनेयादितत्त्वप्रकाशैः अमन्दारमूलैरमन्दारमालैः अरामाभिधेयैरलम् दैवतैर्नः असिन्धुप्रकोपैरवन्द्यप्रतापैः अबन्धुप्रयाणैरमन्दस्मिताढ्यैः अदण्डप्रवासैरखण्डप्रबोधैः अरामाभिधेयैरलम् दैवतैर्नः हरे राम सीतापते रावणारे खरारे मुरारे सुरारे परेति लपन्तम् नयन्तम् सदा कालमेवम् समालोकया लोकया शेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेद्य नमस्ते सदा वानराधीशवन्द्य नमस्ते नमस्ते सदा रामचन्द्र प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्ग प्रयातम् परम् वेदसारम् मुदा रामचन्द्रस्य भक्त्या च नित्यम् पठन् सन्ततम् चिन्तयन् स्वान्तरङ्गे
स एव स्वयं रामचन्द्रः स धन्यः स एव स्वयं रामचन्द्रः स धन्यः।